जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
जपाकुसुमसङ्काशं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं महाधुतिं
तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्काशं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं माधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः।
जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय नमः। जपाकुसुमसङ्कासं काश्यपेयं महाधुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं शत्रुनाशाय ॐ ह्रीं ह्रीं सूर्याय